ॐ श्रीगुरुभ्यो नमः। ॐ श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Now we are practicing chapter 3, 29th verse. Just repeat after me three times. प्रकृतेर्गुणसम्मूढाः, प्रकृतेर्गुणसम्मूढाः। प्रकृतेर्गुणसम्मूढाः, प्रकृतेर्गुणसम्मूढाः। Na प्रकृते is ana, okay, that na sound. प्रकृतेर्गुणसम्मूढाः। प्रकृतेर्गुणसम्मूढाः, प्रकृतेर्गुणसम्मूढाः, प्रकृतेर्गुणसम्मूढाः। सज्जन्ते। सज्जन्ते। गुणकर्मसु। गुणकर्मसु। सज्जन्ते गुणकर्मसु। सज्जन्ते गुणकर्मसु, सज्जन्ते गुणकर्मसु, सज्जन्ते गुणकर्मसु। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। प्रकृतेर्गुणसम्मूढाः सज्जते कर्मसु। सज्जन्ते गुणकर्मसु। सज्जन्ते गुणकर्मसु। One more time. सज्जन्ते गुणकर्मसु। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो। तान कृत्स्नविदो, तान तान् कृत्स्नविदो। कृत्स्नविदो मन्दान्। तान कृत्स्नविदो मन्दान्, तान कृत्स्नविदो मन्दान्, तान कृत्स्नविनो विदो मन्दान्। तान् कृत्स्नविदो मन्दान्। तान कृत्स्नविदो मन्दान्। कृत्स्नविन्न। कृत्स्नविन्न। विचालयेत्। विचालयेत्। कृत्स्नविन्न विचालयेत्। कृत्स्नविन्न विचालयेत्। कृत्स्नविन्न विचालयेत्। कृत्स्नविन्न विचालयेत्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयत्। विचालयेत्। विचालयेत्। कृत्स्नविन्न विचालयेत्। कृत्स्नविन्न विचालयेत्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। तान् ओके। कृत्स्नविदो मन्याद्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढः सम्मूढाः। सम्मूढाः सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नवि कृत्स्नवि तान कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। One time. प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। Very good. Hari Om Tat Sat.